अपवित्र पवित्रो वा सर्वावस्थान् गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सा बाह्यान्तरशुचिः पुण्डरीकाक्षाय नमः। सुमनसवन्दिता सुन्दरि माधवी चन्द्रसहोदरि हेममये मुनिगणवन्दिता मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजिता सद्गुणवर्षिणि शान्तयुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय मां। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणी नमोस्तुते। Please subscribe and like my channel. Please share my videos. Thank you.